ईश्वरेगम् सर्वभूतानां तामिहोपह्वये श्रियम् श्रीर्मे भजत अलक्ष्मीर्मे नश्यत मनसः काममाकोतिम् वाचः सत्यमसेमहे असो नागुम् रूपमन्नश्च मयि श्रीश्रयताम् यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियम् भासय मे कुले मातरम् पद्ममालिनीम् आपस्रजन्तु स्निग्धानि चिक्लीतवस मे गृहे निज देवीम् मातरम् त्रियम् वासय मे कुले आर्द्राम् यःकर्णीम् इष्टिम् सुवर्णाम् हेममालिनीम् सूर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो ममावह आर्द्राम् पुष्करिणीम् पुष्टिम् पिङ्गलाम् पद्ममालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो ममावह ताम आवह जातवेदो